अथ निर्गुणमानस पूजा शिष्य उवाच अखंडे सच्चिदानंदे निर्विकल्पैकरूपिणे स्थिते अद्वितीय भावेपि कथं पूजा विधेयते पूर्णस्यावाहनं कुत्र सर्वाधारस्य चासनं स्वच्छस्य पाद्यमर्घ्यं च शुद्धस्याचमनं कुतः निर्मलस्य कुतः स्नानं वासो विश्वोदरस्य च अगोत्रस्य त्ववर्णस्य कुतस्तस्योपवेतकं निर्लेपस्य कुतो गन्धः पुष्पं निर्वासनस्य च निर्विशेषस्य का भूषा कोऽलङ्कारो निराकृतेः निरञ्जनस्य किं धूपैर्दीपैर्वा सर्वसाक्षिणः निजानन्दैकतृप्तस्य नैवेद्यं किं भवेदिह विश्वानन्दायितुस्तस्य किं ताम्बूलं प्रकल्प्यते स्वयं प्रकाशचिद्रूपो यो सावर्कादिभासकः गीयते श्रुतिभिस्तस्य नीराजनविदेः कुतः प्रदक्षिणामनन्तस्य प्रणामोद्वयवस्तुनः वेदवाचामविद्यस्य किं वा स्तोत्रं विधेयते अन्तर्बहि संस्थितस्योद्वासना विदेः कुतः गुरुर्वाच आराधयामि मणिसन्निभमात्मलिङ्गम् मायापुरे हृदयपङ्कजसन्निविष्टम् श्रद्धानदे विमलचेत्तजलाभिषेकैर्नित्यं समाधिकुसुमैर्न पुनर्भवाय अयमेको वसिष्ठोऽस्मीत्येवमावाहयेच्छिवम् आसनं कल्पयेत्पश्चात् स्वप्रतिष्ठात्मचिन्तनम् पुण्यपापारजः सङ्गो मम नास्तीति वेदनं पाद्यं समर्पयेद्विन्द्वन् सर्वकल्मषनाशनम् अनादेकल्पाविद्रिता मूला ज्ञानजलाञ्जलिं विसृजेदात्मलिङ्गस्य तदेवार्घ्यसमर्पणम् ब्रह्मानन्दाब्धिकल्लोल कणकोट्यंशक्लेशकं पिबन्तीन्द्रादय इति ध्यानमाचमनं मतं ब्रह्मानन्दजलेनैव लोकाः सर्वे परिप्लुता अच्छेद्योऽयमिति ध्यानमभिषेचनमात्मकः निवारणचैतन्यं प्रकाशोऽस्मीति चिन्तनम् आत्मलिङ्गस्य सद्वस्त्रमित्येवं चिन्तयेन्मुनेः त्रिगुणात्मा शेषलोकमालिकासूत्रमस्म्यहम् इति निश्चयमेवात्र युपवीतं परं मतम् अनेकवासनामिश्र प्रपञ्चोऽयं धृतो मया नान्ये नित्यनुसन्धानमात्मनश्चन्दनं भवेत् रजः सत्त्वतमो वृत्ते त्यागरूपैस्ति लाक्षतये आत्मलिङ्गं यजिन्नित्यं जीवन्मुक्ते प्रसिद्धये ईश्वरो गुरुरात्मेते भेदत्रयविवर्जितये बिल्वपत्रैरद्वितीयैरात्मलिङ्गं यजेच्छिवं समस्तवासनात्यागं
धूपं तस्य विचिन्तयेत् ज्योतिर्मयात्म विज्ञानं दीपं संदर्शयेत् बुधः नैवेद्यमात्मलिंगस्य ब्रह्माण्डाख्यं महोदनं पिबानन्दरसं स्वादो मृत्युरस्योपसेचनम् अज्ञानोच्छिष्टकरस्य क्षालनं ज्ञानवारिणा विशुद्धस्यात्मलिंगस्य हस्तप्रक्षालनं स्मरेत् रागादिगुणशून्यस्य शिवस्य परमात्मनः सरागविषयाभ्यास त्यागस्ताम्बूलचर्वणम् अज्ञानद्वन्द्वविध्वंस प्रचण्डमतिभास्करम् आत्मनो ब्रह्मताज्ञानम् नीराजनमिहात्मनः विविधब्रह्मसन्दृष्टेर्मालिकाभिरलङ्कृतम् पूर्णानन्दात्मतादृष्टिम् पुष्पाञ्जले मनुस्मरेत् परिभ्रमन्ते ब्रह्माण्ड सहस्राणि महीश्वरे कूटस्थाचलरूपोऽहमिति ध्यानं प्रदक्षिणं विश्ववन्द्योऽहमेवास्मि नास्ते वन्द्यो मदन्यतः इत्यालोचनमेवात्र स्वात्मलिङ्गस्य वन्दनम् आत्मनः सत्क्रिया प्रोक्ता कर्तव्या भावभावना नामरूपव्यतीतात्मा चिन्तनं नाम कीर्तनं श्रवणं तस्य देवस्य श्रोतव्या भावचिन्तनं मननं त्वात्मलिङ्गस्य मन्तव्या भावचिन्तनं ध्यातव्या भावविज्ञानं निदिध्यासनमात्मनः समस्तभ्रान्ते विक्षेप राहित्येनात्मनिष्ठता समाधेरात्मनो नाम नान्यच्चित्तस्य विभ्रमः तत्रैव ब्रह्मणे सदा चित्तविश्रान्तिरिष्यते एवं वेदान्तकल्पोक्ता स्वात्मलिङ्गप्रपूजनं कुर्वन्नामरणं वापे क्षणं वासु समाहितः सर्वदुर्वासनाजालं पदपांशुमिव त्यजेत् विधूयाज्ञानदुःखौघं मोक्षानन्दं समश्नुते इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः विरचिता निर्गुणमानसपूजा सम्पूर्णा।